तन्मने बाहुभ्यामुदते नमः यादयुषः शिवतमा शिवम् बभूव ते धनुः शिवाशव्याया पदया नो रुद्रमृडया या ते रुद्रशिवा तनोरघोरापापकाशिनी तया नस्तनुवासन्दमया गिरिछन्दाभिजाकशीः यामिषङ्गिरिषण्डहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् गुरुमाहिपुंसेः पुरुषम् जगते शिवेन रजसा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगतयक्ष्मगुम् सुमहासे अध्यवोजदभिभक्ता प्रथमो देवाभिषक् अहेकश्च सर्वान् सर्वास्तयानुधान्यः असौ यस्ताम्रो अर्णवुदबभ्रस्वमङ्गलः ये चेमागम् रुद्राभितो दिक्षुश्रिता सहस्रशो वैशाकुम्भेन यीमहे असौ योपसर्पतिनीलग्रीवो विलोहितः उग्रैणम् गोपा अदृशन्नदृशन्नतहार्यः उग्रैणम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय पीठुके अथो ये अस्य सत्त्वानोहन्येभ्यो करन्नमः प्रबलमञ्जन्मनस्तमुभयोराग्नियोज्याम् यास्कते हस्तैषवः पराता भगवो वप अवतत्यधनस्त्वगुम् सहस्राक्षसते सुधे विशेर्यशल्यानामुखा शिवो नः सुमना भव विद्यन्धनः कपद्दिनो विशल्यो मानवागुम्भुत अनेशन्नः शेषव आभुरस्य निषङ्गतिः या ते हेतर्मे भक्तमहस्ते बभूवते धनुः तया स्वान् विश्वतस्त्वमयक्ष्मया परिभ्रुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तपधन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यदि शुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय